कर्मसंज्ञा यत्र अस्ति तत्र द्वितीया विभक्तिः प्रयुक्तव्या चेदपि मातृभाषायाम् अद्यत्वे तत्र द्वितीया विभक्तिः परित्यक्ता सर्वासु भारतीयभाषासु। यथा मैं फल खाता हूँ इति हिंदी, कन्नड़ भाषायां नानु हण्णन्नु तिन्नुत्तेने, तेलुगु भाषायां पंडु इति वदति चेत् द्वितीया विभक्ति विना प्रथमान्तम् अभवत्। द्वितीयान्तं किं? प्राचीन तेलुगु पश्यतु, पंडनु पंडोनो इति किमपि अस्ति। इदानीं कन्नड भाषायां हण्णु तिन्तेने इति तावदेव वदन्ति। हण्णन्नु अन्नु इति विभक्ति द्वितीया विभक्तिं परित्यक्तवन्तः सर्वास्वपि। एवं विभक्ति रूपं मातृभाषायां परित्यक्तं द्वितीया विभक्ति रूपम्। अतः अथवा द्वितीया विभक्तिः परित्यक्ता कर्म स्थाने। संस्कृते अपि तथैव वदामः। अहं विद्यालये गच्छामि इति चषकः गच्छामि, एकः विषयः। द्वितीयविषयः, तत्र एकस्य मातृभाषायाम् अन्या विभक्तिः भवति, संस्कृते अन्या विभक्तिः भवति। तेन कारणेन दोषाः भवन्ति। एतद्विषये यदि अस्माकं दोषपरिष्कारः करणीयः, भवद्भिः किं पुस्तकं पठनीयम्? उदाहरणार्थं यदि किञ्चित् पुस्तकपठनेन भवन्तः हिण्ट्स् क्लू प्राप्तुं, सूचनाः प्राप्तुं शक्नुवन्ति। शुद्धिकौमुदी इति पुस्तकमस्ति, भवत्सु के पठितवन्तः? भवत्सु बहुशः कोऽपि के दृष्टवन्तः? भवतां सर्वेषां कस्य कस्य समीपे अस्ति? ओ, सर्वेषां समीपे अस्ति। शुद्धिकौमुदी पुस्तकं पठतु। तत्र एवं भिन्नभिन्नप्रकारस्य दोषाः दत्ताः। ते दोषाः किमर्थं भवन्ति इत्यपि उक्तमस्ति। शुद्धरूपं किम् इत्यपि उक्तमस्ति। तथैव द्वितीयं पुस्तकं भाषापाकः, जनार्दन हेगडे महोदयस्यैव। शुद्धिकौमुदी भाषापाकः इति पुस्तकद्वयं पठन्ति चेत् भवतां भाषाविषये चिन्तनं कुत्र कुत्र करणीयमिति ज्ञानं भवति। अग्रे भवन्तः सावधानाः भवन्ति। स्पष्टमभवत् किल? अत्यन्तम् आवश्यकमस्ति। इदानीं भवतां सः समयः, एतावत्पर्यन्तं वयं न उक्तवन्तः। इदानीम् अहम् आग्रहपूर्वकं भवतां समीपे निवेदनं कुर्वन् अस्मि। इदानीं भवद्भिः तत् अवश्यं करणीयम्। अन्यथा भवतां छात्राणाम् अन्यायं भवति। भवन्तः भवतां छात्राणां कृते अन्यायं कुर्वन्ति। अशुद्धं तान् श्रावयन्ति। यत् श्रुतं ते तत् भवतां मुखात् यदा अशुद्धभाषा आयाति तामेव अशुद्धां श्रुत्वा ते तथैव वदन्ति। तत् न भवेत्। इदानीम् अस्माकं दोषं कर्तुम् अधिकारः नास्ति। यदा ड्रैविंग तन्मध्ये लर्निंग एल् बोर्ड आसीत् तदा दोषं कर्तुम् अनुमतिः आसीत्। इदानीं एल् बोर्ड नास्ति, भवतां DL अस्ति। अस्तु, तत्र पुनः विभक्तिसम्बन्धे एकः विषयः प्रधानतया। तथा तु बहूनि स्थानानि सन्ति। शब्दस्य किं लिङ्गम् इति, मूलतया किं लिङ्गम् इति अस्माकम् अवलोकनं न भवति। नित्यं तद्विषये चिन्तनं न भवति। सन्तोषः अथवा सन्तोषं, तिलकम् अथवा तिलकः, देहः अथवा देहं, शरीरः अथवा शरीरं। इदानीं बहूनाम् अथवा केषाञ्चित् शब्दानां लिङ्गद्वयम् अस्ति। देहः अपि भवति, देहम् अपि भवति। तथा गृहः गृहं द्वयं न भवति, गृहम् एकमेव। तर्हि किं शब्दानां लिङ्गविषये एतत् चिन्तनेन आगच्छति, अन्यथा न आगच्छति।
तदर्थं नित्यं जिज्ञासा आवश्यकी। भवतां मनसि संशयाः उत्पद्येरन्, प्रश्नाः उत्पद्येरन्, यस्य संशयः न भवति, यस्य मनसि प्रश्नः न उत्पद्यते किं लिङ्गम् इति अथवा एतादृशं किं रूपम् इति, तस्य भाषाविकासः न भवति। यस्य अधिकाः प्रश्नाः उत्पद्यन्ते तस्य शीघ्रं शीघ्रम् अभ्यासः भवति। लिङ्गविषये, विशेषणविशेष्य सम्बन्धविषये, तत्र विशेषणं विशेष्यम् एकस्मिन् लिङ्गे अथवा एकस्यां विभक्तौ भवति अस्माकं व्यवहारे, विशेष्यम् अन्यस्मिन् लिङ्गे अन्यस्मिन् वचने वा भवति, तेन दोषः भवति विशेषणविशेष्यसम्बन्धे। पुनः प्रत्ययानां सम्बन्धे, कदा प्रत्ययाः इदानीम् इनि इति स्त्रीलिङ्गे नि इति अन्तं भवति, का इति अन्तं भवति, इका इति अन्तं भवति, नर्तिका इति वा नर्तकी इति वा, की इत्यपि क्वचित् केषाञ्चित् शब्दानां श्रूयते, इका इत्यपि केषाञ्चित् शब्दानां श्रूयते। तत् किम्? इदानीं भवतां मनसि एवं प्रश्नाः उत्पद्यन्ते उत न इति एकः प्रश्नः। प्रश्नः उत्पन्नः चेत् अनन्तरं किं क्रियते इति द्वितीयः प्रश्नः। वदतु, प्रश्नाः उत्पद्यन्ते उत न भवतां मनसि? बहु उत्पद्यन्ते, स्वल्पेषु केचन केचन। इदानीं वयं कन्दुकः कन्दुकम् इति द्वयमपि अस्ति। वयं तत्र शिबिरेषु वयं कन्दुकम् इति पाठयामः। तत्र पुस्तके कन्दुकः अपि भवति। कथं पाठयामः वयं? तत्र द्वयमपि पाठयतु, चिन्ता नास्ति। तत्र पुल्लिङ्गे वयं पुस्तके यदस्ति तत् पाठयतु। इदानीम् अन्ततो गत्वा तेनापि लिङ्गद्वयमपि ज्ञातव्यं। शब्दः लिङ्गद्वये अस्ति। प्रथमस्तरे कन्दुकम् इति पाठयतु, अनन्तरस्तरे कन्दुकः अपि भवति इति वदतु, चिन्ता नास्ति। अन्ततो गत्वा तेन द्वयमपि ज्ञातव्यम्। इदानीं संशयाः भवन्ति चेत् भवद्भिः अग्रिमं कार्यं करणीयं, शब्दकोशः परिशीलनीयः। कस्य कस्य समीपे शब्दकोशः अस्ति? हस्तम् उपरि करोतु। दक्षिणहस्तः, वामहस्तः अशुभकार्यं वामहस्तेन करोतु। न, अस्माकं संस्कृत्याः भागः। वयम् उत्तरक्रिया इत्यादि अशुभकार्याणि वामहस्तेन कुर्मः। परन्तु किम्, अद्यत्वे अयं प्रथा गता। इदानीं देहलीं उत्तरभारते बहुत्र केषुचित् मन्दिरेषु भवन्तः कल्पनां कर्तुं न शक्नुयुः। अर्चकः वामहस्तेन प्रसादं ददाति। पादस्पर्शं कुर्वन्ति किल जनाः, वामहस्तेन पादस्पर्शं कुर्वन्ति। अभवत् ह्रासः, संस्कृत्याः ह्रासः। तदपि प्रसिद्धजनाः एवं कुर्वन्ति चेत्, यदा नरेन्द्रमोदी तत्र मुख्यमन्त्री तृतीयवारम् अभवत् किल, मातुः समीपं गतवान्, तदा टीवी मध्ये तत्र सर्वम् आगतं, गत्वा मातुः वामहस्तेन नमस्कारं कृतवान्। द्रष्टुमेव अरे वा, अस्माकं हृदयाघातः अभवत्। अस्तु, भवतु, केवलम् उदाहरणार्थम् उक्तवान्। भवती अन्यथा न चिन्तयतु। यदा सा एव करोति, सर्वे मन्दिरे अर्चकः एव एवं करोति, भवत्याः का कथा? अस्तु, तर्हि एवं इदानीं प्रत्ययानां विषये, तद्विषये, लिङ्गविषये सर्वं शब्दकोशं पश्यति चेत् भवताम् इदानीं वदतु, जनवरी मासे, फेब्रवरी मासे अथवा मार्च मासे कस्मिन्नपि मासे भवान् कतिवारं शब्दकोशं दृष्टवन्तः? प्रतिनित्यं बहुवारं। किं निमित्तं? शब्दार्थनिमित्तं दृष्टवन्तः? शब्दस्य कः अर्थः तदर्थं दृष्टवन्तः न वा? लिङ्गं ज्ञातुं न दृष्टवन्तः, प्रत्ययं ज्ञातुं न दृष्टवन्तः। सत्यं वदतु। शब्दार्थनिमित्तं दृष्टवन्तः। अग्रिममासेषु प्रत्ययार्थम् अपि यदि भवताम् इतोपि ज्ञानम् अधिकं सम्पादनीयं, तत्र उपसर्गः कः, धातुः कः, प्रत्ययः कः इति प्रत्येकं शब्दस्य परिशीलनं करोतु। तदर्थम् उपयुक्तं पुस्तकं आप्टे
वामनशिवराम आप्टे महोदयस्य संस्कृत-हिन्दी-शब्दकोशः अधिक उपयुक्तः। तत्र धातुः प्रत्ययः पृथक् दत्तः। कन्नडभाषायां चेत् चक्रवर्तिराजगोपालाचारी तस्य महोदयस्य। एवं भिन्नभिन्नभाषासु भिन्नभिन्न एतत् भवितुमर्हति। चक्रवर्तिराजगोपालाचारी इति शब्दार्थकौस्तुभ इति एतदस्ति। सो अन्य शब्दार्थकौस्तुभमध्ये अपि भवेत् धातुः प्रत्ययः। संस्कृत टु हिंदी शब्दकोशं यदि द्रष्टुं शक्नोति उत्तमम्। आप्टे शिवराम आप्टे VS आप्टे। संस्कृत कन्नड राजगोपाल चक्रवर्ती राजगोपालाचार्यः इति बेङ्गलूरे अस्ति। तस्य 5 वाल्यूम् पुस्तकानि सन्ति। हाँ, बृहत् शब्दकुसुमाकरे शब्दरूपाणां विषये अस्ति। तत्र कृदन्तरूप एवमेव कृदन्तरूपाणाम् एतदर्थं ज्ञानार्थं बृहद्धातुकुसुमाकरः अत्र अस्ति। कृदन्तशब्दानां कृदन्तकोशः अपि अस्ति, परन्तु हाँ, कृदन्तकोशः अपि भवितुमर्हति। अथवा कृदन्तरूपमाला इति चेन्नैतः एकं प्रकाशितमस्ति 4 वाल्यूम्। सौत् इण्डिया संस्कृत प्रचार कृदन्तरूपमाला भवति। तत्र प्रत्ययानां विशेषपुस्तकम् अस्ति वा? इत्युक्ते कथं भवति तेषां तदेव बृहद्धातुकुसुमाकरः। तत्र पाठाः न भवन्ति किल? प्रत्ययस्य पाठरूपेण उदाहरणरूपेण तत् न भवति। अन्य पुस्तकानि सन्ति, अत्र उपलब्धं नास्ति बहुशः। कृत् प्रत्ययः इति एकं पुस्तकमस्ति। पुष्पादीक्षित पुस्तकम् अत्र अस्ति, तिङ्कृत् कोशः इति। तत्र पाठः इव न भवेत् बहुशः। एतस्य युधिष्ठिरमीमांसकस्य पुस्तकं भवितुम् अर्हति। एतं पृच्छतु, मनीषं पृच्छतु। नो चेत् कृत्प्रत्ययाः इति गोपबन्धुमिश्र इत्यस्य पुस्तकमस्ति, कृत्प्रत्ययाः इति। एवं पुस्तकानि सन्ति वस्तुतः। हाँ, तद्धितप्रत्ययविषये किमपि पुस्तकम् अस्ति वा? हाँ, तद्धितकोशः इति पुस्तकमस्ति। अत्र उपलब्धं नास्ति इदानीम्। अहं रेफरेन्स् प्रेषयितुं शक्नोमि यदि भवन्तः मह्यम् ईमेल् प्रेषयन्ति। अकस्मात् अत्र भवतां किमपि पुस्तकम् उपलब्धं न भवति, भवन्तः अत्र बुक् स्टोर् जनान् सूचयन्तु, ते मह्यं पत्रं प्रेषयन्ति, अहं भवद्भ्यः ततः प्रेषयामि। कमपि व्यवस्थां कर्तुं शक्यते। हाँ, तत्रापि दत्तवन्तः। इदानीं भवद्भिः एतस्मिन् स्तरे इदानीं कृत्प्रत्ययानां तद्धितप्रत्ययानाम् अपि अभ्यासः करणीयः। शब्दानां विभागं कृत्वा रूपाणां, तथैव तिङन्तरूपाणां परिशीलनार्थं धातुरूपनन्दिनी इति जनार्दन हेगडे महोदयस्य। सर्वेषां धातूनां सर्वेषु लकारेषु रूपाणि तत्र सन्ति। धातुरूपनन्दिनी, हाँ, जनार्दन हेगडे महोदयस्य। अत्र इदानीं न दृष्टं, स्टाक् नास्ति। हाँ, भवन्तः बुक् स्टोर् मध्ये भवति, तत्र आन्लैन् प्राप्तुं शक्नोति। बहु उत्तमपुस्तकम्। एतानि पुस्तकानि सर्वदा भवतां समीपे भवेत्। तिङन्तरूपाणां परिशीलनाय धातुरूपनन्दिनी, कृदन्त एतदर्थं कृदन्तकोशः अथवा बृहत् धातुकुसुमाकरः, शब्दरूपाणां परिशीलनाय बृहत् शब्दकुसुमाकरः, आप्टे कोशः, तत्र सरलतया कस्यापि शब्दस्य लिङ्गं प्रत्ययं सर्वं ज्ञातुम् एतादृशानि एवं कतिचन पुस्तकानि रेफरेन्स् निमित्तं। शुद्धिकौमुदी तत् अवश्यं द्रष्टव्या। एतेन शब्दशुद्धता आयाति।
शब्दानां शुद्धता अवगतं किल? वाक्यशुद्धता निमित्तं भवद्भिः तत्र भाषापाकः, शुद्धिकौमुदी, पुनः कारक पुस्तकमस्ति किल, कारकव्यवस्थायाः विभक्तिव्यवस्था तस्य सम्यक् मनसि स्थापनं करणीयं। पुनः भवतां इदानीं भाषाप्रयोगसमये शब्दानां निर्माणं करणीयं भवति, सुन्दरप्रयोगाः करणीयाः, नाम संक्षेपेण प्रौढभाषया प्रयोगः करणीयः। समासस्य अभ्यासं करोतु। भवतां विचार अभिव्यक्तिं कर्तुं भाषायां प्रभुत्वं स्थापनीयं, प्राप्तव्यम् अधिकारः, कमाण्ड् ओवर् द लैंग्वेज। यथा यथा मनसि भावः उत्पद्यते, विचारः, तथा तथा विचारम् अभिव्यञ्जयितुं समासः उपकारं करोति। संक्षेपेण वक्तुं समासस्य अभ्यासं करोतु। वस्तुतः समासानाम् अभ्यासार्थं स्मरणार्थं बहुकालः आवश्यकः न भवति। एकमासे भवन्तः समासं स्मरणे कर्तुं शक्नुवन्ति। तत्सदृश अन्य समस्तपदानां निर्माणं भवन्तः कर्तुं शक्नुवन्ति। बहु लाभाय भवति वाक्यस्तरे। आहत्य भवतां शब्दभण्डारः वर्धनीयः चेत् भाषा सुन्दरी करणीया। शैली, शब्दभण्डारं शैलीं च वर्धयितुम् उपायः नाम काव्यानाम् अध्ययनं, पठनम्, अध्ययनम्। इदानीं वयं तत् बहु कुर्वन्तः न स्मः। पश्यतु, संस्कृतभाषा इदानीम् अधिगता। अनन्तरं किं? वयं किं निमित्तं संस्कृत अभ्यासं कृतवन्तः? वदतु, किं निमित्तं भवन्तः संस्कृत अभ्यासं कृतवन्तः? गीता ज्ञातव्या, रामायणं पठनीयम्, उपनिषदः पठनीयाः, एतदर्थं खलु? इदानीं भाषा अभ्यस्ता, परन्तु यदर्थं भाषाभ्यासस्य आरम्भं कृतवन्तः तत् इदानीं कुर्वन्तः न सन्ति। करणीयं, काव्यानि पठनीयानि, वाल्मीकिरामायणं पठतु, पञ्चतन्त्रं पठतु, शब्दकोशं स्थापयित्वा पठतु, भोजप्रबन्धं पठतु, अथवा इदानीं संस्कृतभारत्याः 100 पुस्तकानि सन्ति नूतनानि, गद्यात्मकानि, सरलसंस्कृतं, परन्तु तत्रापि शुद्धभाषा। यत्किमपि एकं पुस्तकं स्वीकृत्य भवद्भिः एकमेव 3 वारं पठनीयं। कारणं वदामि। प्रथमवारं यदा पठति, तत्र कथा भवतु अथवा अन्य लेखः भवतु, प्रथमवारं यदा पठति तदा तत्रत्य विषयवस्तु उपरि भवतां ध्यानं भवति, भाषाविषये न भवति। विषय उपरि अवधानं भवति प्रथमपठने। द्वितीयवारं यदा पठति तदा तत्रत्य शब्दानां पदानां विषये अवधानं भवति। तृतीयवारं यदा पठति वाक्यरचनाविषये, शैलीविषये अवधानं भवति। व्याकरणविषये डीप् गभीरं चिन्तनं भवति। अतः 3 वारं पठनीयम् इति कथ्यते। पञ्चतन्त्रं, हर्षचरितं, चम्पूरामायणं, रघुवंशम्, एवं किमपि स्वीकृत्य अथवा वाल्मीकिरामायणं स्वीकृत्य प्रतिदिनं 15 निमेषाः, अर्धघण्टा तावन्तं समयं दिने निश्चिनोतु। प्रातः 6:00 सार्धषड्वादनं मम संस्कृतपठनं नाम एतदेव मम भगवतः पूजा इति चिन्तयतु। प्रतिदिनम् अर्धघण्टा। एवं यदि पठन्ति तदा भवतां यदा पठति येषां शब्दानाम् अर्थः न ज्ञातः अधोरेखां करोतु। एवम् अधोरेखां कृत्वा कृत्वा अग्रे अग्रे गच्छतु। तदनन्तरं कोशपरिशीलनं कृत्वा अर्थं जानातु। भवतः
शब्दभण्डारं वर्धते। अनया रीत्या एतत् करणीयम्। इतोपि शब्दभण्डारं वर्धयितुम् अपरः उपायः, एकं धातुं स्वीकृत्य तस्य धातोः के शब्दाः भवन्ति तद्विषये चिन्तनं। तिङन्तरूपाणि कति भवन्ति, कृदन्तरूपाणि कति भवन्ति, तद् चिन्तयतु। अपूर्वाणां धातूनाम् अन्वेषणं करोतु। इतोपि भवद्भिः एतस्मिन् स्तरे करणीयम्, उपसर्गाणां विषये अभ्यासं करोतु। इदानीं सूक्ष्म अर्थं प्रकटयितुं भिन्नभिन्न उपसर्गाणां कॉम्बिनेशन् कृत्वा करोति, तस्य अभ्यासं करोतु। कथं करणीयं? उत्तमप्रश्नः। एकं तु इदानीं यं कमपि शब्दं स्वीकरोतु, तस्मिन् के उपसर्गाः भवन्ति इति चिन्तनं करोतु। शब्दान् स्वीकृत्य विभागस्य आरम्भं करोतु। इदानीं एक कृ इति धातुना सह कृ कार इति कृति इत्यादि अस्ति किल, ततः पूर्वं किं किम् आयाति? तिरस् तद् शब्दानाम् अन्वेषणं करोतु। कृति अभवत्, तत्र संस्कृतिः, प्रकृतिः, आकृतिः, विकृतिः, अत्र सर्वत्र एकैक उपसर्गः अभवत्। विकृतिः, आविष्कृतिः। इदानीं द्वे उपसर्गे यत्र यत्र स्तः, द्वौ उपसर्गौ यत्र यत्र स्तः, तादृशानाम् अन्वेषणं करोतु। तथा यदि तद्विषये यदि अधिकम् एतत् कर्तुम् इच्छन्ति, उपसर्गार्थचन्द्रिका इति 5 वाल्यूम् पुस्तकानि सन्ति। रेफरेन्स् निमित्तं किञ्चित् चारुदेव शास्त्री इति लेखकः, मोतीलाल बनारसीदास पब्लिकेशन्। तद्विनापि भवन्तः एतद् आप्टे संस्कृत-हिन्दी-कोशं प्राप्नुवन्ति। नो चेत् भवन्तः उत्तम उपायं वदामि, सरलं, वाल्मीकिरामायणं पठतु। तत्र पदानां, तत्र उपसर्गपूर्वकपदानि बहूनि सन्ति। श्लोकं पठन्ति चेत् भवतां तत्र अन्वेषणं करोतु। यत्र उपसर्गयुक्त पदम् अस्ति, कृदन्तपदं भवतु, तिङन्तपदं भवतु, अधोरेखं करोतु। अर्थभेदः कः इति पश्यतु कोशे। भिन्नभिन्न उपसर्गाणां कारणेन अर्थः भिन्नः भिन्नः भवति। कोशे तत् सर्वं भवति वा? भवति भवति। आप्टे संस्कृत-हिन्दी-कोशे अस्ति, अन्यकोशेषु विरलम्। एतन्मध्ये भवति, शब्दार्थकौस्तुभ अथवा वाचस्पत्यं तत्रापि भवति। उपसर्गाणाम् एतद्विषये एतत् सर्वं प्रगत अध्ययनं भाषायाः। अस्माभिः इदानीं तत् करणीयमस्ति। तदा एव वयं यथा अपेक्षितं तथा कर्तुं शक्नुमः। अन्यत् कार्यद्वयम् इदानीं भवद्भिः सर्वैः करणीयमस्ति। अन्यत् कार्यद्वयम्, एकं तु पठनकार्यं। भवत्सु तथा कार्यकर्तृरूपेण वयम् इदानीं समयं दद्मः, पाठयामः, कक्षां चालयामः, एतत् सर्वम् अस्त्येव। तदतिरिच्य यानि पाठ्यकक्ष्यानिमित्तं यावत् पाठनीयं, तदर्थं यत् अध्ययनं करणीयं, सज्जता, रेफरेन्स्, तत्सर्वं क्रियते। परन्तु संस्कृतस्य एकं पुस्तकम् अहं पूर्णं पठितवान् इति, तथा किं पुस्तकं गत एकवर्षे किमपि एकं पुस्तकं मया पूर्णं पठितम् इति कोऽपि वक्तुं शक्नोति? युगावतारम्, आवरणं, संक्षेपरामायणं, मृत्युः चन्द्रमसः पूर्णं पठितवान्, पूर्णपुस्तकम्। अन्य कथाः बहु पठिताः, सन्देश। परन्तु सर्वदा भवन्तः एकवारमेव पठन्ति, द्वितीयवारं न पठन्ति।
इतः परं द्वितीयवारं पठतु। प्रथमवारपठनसमये वस्तु कथावस्तुविषये चिन्तनं भवति, भाषाविषये चिन्तनं न भवति। द्वितीयवारं यदा पठति भाषाविषये चिन्तनं भवति। ततः कति नूतनशब्दाः ज्ञाताः इति अन्यत्र लिखित्वा स्थापयतु। इदानीं संस्कृतभारत्या 100 उपन्यासाः प्रकाशिताः सन्ति, कथापुस्तकानि, नावेल्स्। तानि बहूनि भवन्तः पठितुं शक्नुवन्ति। पठनीयम् इदानीं। बहवः पुस्तकानि पठितवान् भवान्। पाणिनीयप्रवेशः, कारकं, सन्धिसमासः, परन्तु कारकपुस्तकस्य कथापुस्तकम् अहं तत् वदन् अस्मि। तत्सर्वं तत्र हिन्दीभाषया आङ्ग्लभाषया विवरणं पठितवन्तः भवन्तः। तन्न अहं न वदन् अस्मि। संस्कृतभारत्याः अपि एतानि सन्ति किल। इदानीं सामान्य एतद् पुस्तकानि, कथापुस्तकानि पठितानि चेत् पुस्तकेष्वपि इदानीम् उदाहरणार्थं सामान्यकथापुस्तकानि किञ्चित् तत्रैव प्रौढभाषा। इदानीं ऋणविमुक्तिः एकं लघुकथापुस्तकमस्ति, भाषा किञ्चित् प्रौढा अस्ति। धर्मश्री भाषा सरला, सार्थ भाषा किञ्चित् प्रौढा। बहवः उत्तमशब्दाः सन्ति। इदानीं पर्व इति एक कथापुस्तकं प्रकाशितं। पर्व इति बृहत् नूतनं विश्वासमहोदयेन। पर्व बहु उत्तमं। तत् पूर्णं पठति चेत् तत्र भवतामेव वोकाबुलरी बहु अधिका भवति। प्रतिपृष्ठं 2-3 नूतनपदानि भवन्तः प्राप्तुं शक्नुवन्ति। अनुदितपुस्तकं SL भैरप्पस्य पर्व इति 700 पृष्ठानां पुस्तकं विश्वासमहोदयः अनुवादं कृतवान्। बहु उत्तमम् अस्ति। पर्व कन्नडे तदिदं संस्कृते। एतादृशपुस्तकानां भवन्तः अध्ययनं कुर्युः। एतत् आधुनिकम्। एतेन सह चम्पूरामायणं, पञ्चतन्त्रं, रघुवंशं, भोजप्रबन्धः, हर्षचरितम् एतादृशप्राचीनकाव्यानि एतानि पठनीयानि। भवतां भाषा सुन्दरी भवति, शब्दभण्डारम् अधिकं भवति। एकम् एतत् कार्यम् एकवर्षाभ्यन्तरे एतत् लक्ष्यं स्वीकृत्य करोतु। अन्यथा वयं इदानीं भाषास्तरे अग्रे अग्रे न गच्छामः। यदि वेदाः पठनीयाः, शास्त्राणि पठनीयानि, भवतां भाषास्तरः अधिकः भवेत्। तदर्थम् अध्ययनं करणीयं भवति। अन्यथा केवलं वयं सर्वदा L2 L3 कक्ष्याः चालयन्तः भवामः। तत् चालनीयमेव आजीवनं, परन्तु वयं तस्मात् स्तरात् अग्रे गच्छेम। स्पष्टमभवत् किल। अपरं कार्यं लेखनकार्यं। लेखनं नाम अनुवादः, स्वतन्त्रतया लेखनं भागद्वयमस्ति। तत्र किमपि एतत् स्वीकृत्य अनुवादस्य प्रारम्भं करोतु। भवती यत्किमपि एकं कन्नडभाषायां विद्यमानं वार्तां, टेक्स्ट् किमपि इण्टर्नेट् तः किञ्चित् डौन्लोड् करोतु, संस्कृतेन अनुवादं करोतु। तत् पुनः अन्य 2-3 सह परिशीलयतु। भवती अपि अनुवादं करोतु, भवती अपि अनुवादं करोतु, भवान् अपि अनुवादं कृतवान् इति चिन्तयतु। 3 पुनः उपविश्य इदानीं भवत्याः यत् अनुदितं 3 चर्चां कृत्वा कुत्र कुत्र दोषः अस्ति परिष्कारं करोतु। अनन्तरं भवत्याः लिखितं 3 उपविश्य, यदा भवत्याः लिखितस्य भवती एव कदाचित् दोषं न जानीयात्, परन्तु तस्य लिखितस्य भवती जानाति। अन्यस्य दोषान् वयं शीघ्रं अवगच्छामः। स्वाभाविकं, वास्तविकं च। लेखनं सुलभं, सम्भाषणे एव दोषाः न। सम्भाषणसमये एकविधदोषाः भवन्ति, लेखनसमये अनुवादसमये अन्यविधदोषाः भवन्ति। दोषाः तत्रापि भवन्ति। एतत् सत्यं, लेखनार्थम् अधिकसमयः लभ्यते, परन्तु सम्भाषणे अस्माकं परिमितशब्दाः पर्याप्ताः भवन्ति। अपि च इदानीं भाषायां स्तरत्रयमस्ति। सम्भाषणस्तरः, विचार अभिव्यक्तिस्तरः, भावाभिव्यक्तिस्तरः। सम्भाषणसमये सामान्यविषयाणां वयं
भोजनम् अभवत् वा, कदा आगतवान्, किम् अभवत्, किम् एतादृश सामान्यजीवन दैनन्दिनव्यवहारस्य सामान्यकार्याणि यानि भवन्ति तेषां कार्याणां विषये एव सम्भाषणं भवति। वैचारिकचर्चा न भवति, विचारं न उपस्थापयति। परन्तु यदा अनुवादं करोति अथवा अन्य लेखनकार्यं करोति विचारम् उपस्थापयति, विषयम् उपस्थापयति। सामान्य मुण्डेन् अफेर्स् इति आङ्ग्लभाषायां वदति किल, तन्न। सो विचारस्तरः। तृतीयस्तरः भवति भावस्तरः, भावाभिव्यक्ति। वर्णनं करोति, भिन्नभिन्नभावानां प्रकाशनं करणीयं, सौन्दर्यस्य प्रकाशनं करणीयं। तत्र इतोपि अधिकं शब्दसामर्थ्यम् अपेक्षितम्। सो इदानीं सम्भाषणस्तरे, सामान्यव्यवहारस्तरे वयं सर्वे निपुणाः। इदानीं विचाराभिव्यक्तिस्तरः प्राप्तव्यः। तदर्थं लेखनकार्यं करणीयम्। अवगतं किल? कञ्चित् विषयं स्वीकृत्य लेखनं करोतु। अत्र संस्कृतभारती किमर्थम् आवश्यकी? कमपि विषयं स्वीकृत्य संस्कृतिः नाम का? संस्कृतिः इत्यस्य विषये संस्कृतिः नाम का? इदं भवत्याः योगविषयः। योगविषयं स्वीकृत्य करोतु। इदानीम् आसनानि कथं करणीयानि, तस्य यदि अभिव्यक्तिः करणीया, प्राणायामः कथं करणीयः, किमर्थं करणीयः, स्वस्थजीवनं नाम किं, शिशोः वर्धनं कथं करणीयं, कोऽपि विषयः, बालानां पाठनं कथं करणीयम्, एवं कमपि एकं विषयं स्वीकृत्य लेखं लिखतु। लेखनम् अपि च अनुवादः अपि। एतत् कृत्वा अन्यस्य द्वारा पुनः तस्य परिष्कारः करणीयः। भवतां मध्ये भवन्तः एवं मिलित्वा तस्य परिष्कारं कुर्वन्तु। मेलनं न भवति, नेट् माध्यमेन तस्मै प्रेषयतु। सः तस् दृष्ट्वा स्वस्य अभिप्रायं, द्वयोः समीपे टेक्स्ट् अस्ति, फोन् मध्ये सः अपि पुरतः टेक्स्ट् स्थापयति, भवान् अपि पुरतः टेक्स्ट् स्थापयति, दूरभाषया चर्चां करोतु। दोषः तदपि भवतां एतद् न भवति। यत्र कुत्रापि भवतां मध्ये परिष्कारं कर्तुं भवतां सर्वथा शक्यं न भवति, मह्यं प्रेषयतु ईमेल् माध्यमेन। अहं कस्यचित् द्वारा परिष्कारं कारयित्वा भवद्भ्यः प्रेषयामि। अहं स्वयं करोमि अथवा अन्यस्य द्वारा कारयामि। अवगतं किल? आहत्य लेखनं परिष्कारः बहु आवश्यकः इदानीम् एतस्मिन् स्तरे। तु एकवर्षं एतावत् पर्यन्तं श्रवण सम्भाषण कौशलयोः मध्ये एव अस्माकं स्थितिः आसीत्। इदानीम् अग्रिमस्तरः गन्तव्यः, पठनलेखनस्तरः। पठनकार्यम् अधिकं करणीयं, लेखनकार्यम् अधिकं करणीयं। स्पष्टमभवत् कथनं? तर्हि एकवर्षाभ्यन्तरे भवन्तः सर्वे स्वाधीनभाषाः भवन्ति। एतद्विषये किमपि प्रष्टुमिच्छन्ति चेत् पृच्छतु। अहं कुवेम्पु तस्य विवेकानन्द इति एकः पुस्तकः अस्ति, एकं पुस्तकम् अस्ति। तस्य प्रथम चाप्टर् तत् किञ्चित् संस्कृत सादृशमेव लिखितवान् सः। तद् रूपकं, लघुरूपकं विलिख्य अविनाश महोदयेन करेक्ट् कृत्वा एकं रूपकं वयं सज्जीकृतवन्तः। जनवरी 12 तद्दिने बालानां नाटकम् अभवत्। सम्यक्, उत्तमम्। वयं तु प्रतिकक्षायाम् एवं पुस्तकस्थपाठम् अतिरिच्य किमपि विषयं स्वीकृत्य संस्कृतभाषया चर्चां कुर्मः। इदानीं पाठनसम्बन्धे मया अन्यः एकः विषयः वक्तव्यः अस्ति, तत्र आगच्छामि इदानीम् अहम्। एकनिमिषं, मम अन्यः प्रश्नः आसीत्। यदा एकवारं वयम् एतत् निर्णयं कृत्वा प्रारम्भं कृतवन्तः, परन्तु कुत्र स्थगनं भवति इति अस्माकं सर्वेषां ज्ञानस्य परिमितिः अस्ति, तत्रैव स्थगयामः इति। कोऽपि तत्र नेतारूपेण वा इति चालनरूपेण तत् उपविशति चेत् सम्यक् भवति। यथा अस्माकं संशयाः सन्ति तत् प्रष्टुं शक्नुमः, अग्रेपि वयमेव किञ्चित् कर्तुं शक्नुमः। परन्तु यदा कदापि
कस्यापि सहायम् आवश्यकं चेत् तत्र कोऽपि इदानीम् अत्रापि भवत्सोऽपि इदानीं केचन यथा इदानीम् एषः अविनाशस्य साहाय्यं स्वीकृतवती इदानीम् अजित् कृष्णन् सियाटल् मध्ये अस्ति तस्य बहु परिश्रमशीलता अस्ति मनीषस्य अपि बहु परिश्रमशीलता अस्ति एषः अपि बहु परिश्रमं कुर्वन् अस्ति नरेशः अस्ति एवं बहवः अत्र अमेरिकादेशे अपि बहवः सन्ति तेषु कस्यचित् यत्र संशयः अस्ति ड्रैव् स्वतः आवश्यकं चालनं स्वतः आवश्यकं भाषाविषये मार्गदर्शनम् अन्यस्मात् प्राप्तुं शक्यते शारदाजी अस्ति शारदावरदराजन् स्पष्टम् अभवत् कृतवन्तः एकवारं परन्तु तद् अनन्तरं स्थगितम् अभवत् यथा नरेशमहोदय एकवारं नेतृत्वं स्वीकृतवान् तस्य रघुवंशस्य किञ्चित् अभवत् अनन्तरं यदा जनाः त्यक्तवन्तः अनन्तरं तदा एव शारदा महोदया एकवारं किं पाठितवती तत्र किरातार्जुनीयं किमपि पाठितवती आसीत् परिश्रमं कृतवन्तः स्थगितम् इदानीम् अग्रे इतोपि पुनः आरम्भं करोतु इदानीम् अपरः मुख्यविषयः भवन्तः बहुशः सर्वे कक्षां चालयन्ति L2 L3 इत्यादि कक्षाः अपि चालयन्ति किल सर्वे भवती न अन्ये सर्वे चालयन्ति L1 चालयन्ति L2 L3 L4 केपि चालयन्ति मध्ये मध्ये चालयन्ति किल हा तत्रापि तासु कक्षासु अपि इदानीं पठनकार्यं न्यूनम् अस्ति तत्र एकघण्टा पूर्णतया वयं विवरणात्मक व्याख्यानात्मकपाठमेव कुर्मः नियमविवरणं कुर्मः उदाहरणवाक्यानाम् अभ्यासं कारयामः तथैव इदानीं प्रचलति इदानीं द्वित्रः प्रश्नं पृष्टवन्तः मां दूरभाषया किमित्युक्ते छात्राः दीर्घकालं न आयन्ति मध्ये मध्ये ड्राप् औट् भवति तेषां रक्षणार्थं किं करणीयं भवतामपि सः प्रश्नः अस्ति तत्र प्रथमं तावत् भागत्रयम् एकं छात्रस्य स्वयं प्रेरणा सत्वं तस्य प्रयत्नः इत्यादि इत्यादि छात्रसम्बद्धविषयः द्वितीयं शिक्षकस्य परिश्रमशीलता सज्जता व्यवहारः तस्य छात्राणां प्रेरणं तस्य आदर्शः इत्यादि तस्य पाठनकौशलं स द्वितीयभागः तृतीयभागः एकः अस्ति सर्वः अपि संस्कृतपठनाय यदा आगच्छति सः स्वार्थेन आगच्छति उत्तमस्वार्थं किं स्वार्थं मया ज्ञानं प्राप्तव्यं संस्कृतवाङ्मये वेद उपनिषत्सु वेदान्तादि योगादिषु यत् ज्ञानमस्ति तत् मया प्राप्तव्यं तदर्थं संस्कृतं पठनीयं न वा एतदर्थम् आगच्छति वयं सः संस्कृतार्थं न आगतवान् नाम यत् संस्कृते यत् ज्ञानमस्ति तत् प्राप्तुम् आगतवान् परन्तु वयं वर्षद्वयं वर्षत्रयं केवलं संस्कृतमेव दद्मः भाषां पाठयामः तत् किमपि न स्पृशामः तस्य इच्छापूर्तिः न भवति स्वार्थस्य यावत्पर्यन्तं स्वार्थं पूरितं भवति इच्छापूर्तिः भवति तावत् इच्छापूर्तिः न भवति पुनः इच्छाभङ्गः भवति गच्छति तर्हि तत् अपरं दातुम् अस्माभिः प्रयत्नः करणीयः अवगतं किल तर्हि कः उपायः इत्युक्ते तदर्थं एकं तत् द्वितीयं स्वार्थतः सः परार्थं प्रति गच्छेत् अहं केवलम् अहम् एकः ज्ञानी भवामि चेत् न मया अन्येषामपि ज्ञानदानं करणीयं संस्कृत एतत् धर्म संस्कृतिः वाङ्मयम् एतत् सर्वं रक्षणीयं तत्र ममापि कर्तव्यमस्ति अहमपि एतदर्थं कार्यं कुर्याम् इति तस्य यदा विशालचित्रं तस्य मनसि आगच्छति एतत् मम जीवनकार्यम् इति यदा तस्य मनसि आगच्छति जीवनस्य एकं नोबल् पर्पस् सः अवगच्छति तदा सः तत्र आनन्देन तिष्ठति यदा स्वार्थे भवति स्वार्थभङ्गः यदा भवति गच्छति अथवा अन्यस्वार्थम् आगतं प्रयारिटी अन्यदागतम् एतत् परित्यज्य तत्र गच्छति परन्तु स्वार्थम् अतिक्रान्त्य सः यदा
विशालध्येयं प्राप्नोति, तत्र अहमपि एकः भागः इति चिन्तयति, तदा सः आनन्देन तत्र दीर्घकालं तिष्ठति। सो एतत् एवम् अस्माभिः छात्राणां ध्येयदृष्टिदानमपि करणीयं, तर्हि सः अग्रे अग्रे गच्छति इति एकः विषयः। द्वितीयम्, इदानीं L2, L3, L4 इत्यादि कक्षासु अस्माभिः यदि 1 घण्टा पाठः क्रियते, अर्धघण्टा भवान् नियमविवरणं वाक्याभ्यासं कारयतु, अन्य अर्धघण्टा कमपि पाठ्यभागं स्वीकृत्य पठनं कारयतु। पठनं तदर्थमपि, अत एव इदानीं सः भवत्स्वपि बहूनां संस्कृते पठनवेगः नास्ति न वा, मन्दं भवति। किमर्थं वेगः नास्ति? भवन्तः लिपिध्वनिसम्बन्धं न कृतवन्तः। लिपिध्वनिसम्बन्धकरणस्य कश्चन प्रकारः अस्ति। लिपिः तु तदर्थं किं करणीयं? गुरूच्चारणम् अनुच्चारणं कारणीयं। कक्षायामेव L2, L3 सर्वत्र, इदानीम् अत्र कमपि भागं स्वीकरोमि अहं, केवलं सामान्यम् एतदर्थम्। इदानीम् अत्र 195 भागं स्वीकरोतु। 195 पृष्ठं 195 195 पेज् नम्बर्। प्राप्तं? 195 अस्ति किल सर्वेषां? प्राप्तं। हा, इदानीम् अहं द्वितीय पेराग्राफ् तः अहं वदामि, मम अनन्तरं भवन्तः वदन्तु। एवं समतिक्रामत्सु दिवसेषु राजा चन्द्रापीडस्य यौवराज्याभिषेकं चिकीर्षुः प्रतीहारानुपकरण संभार संग्रहार्थमादिदेश। प्रतीहारानुपकरण संभार संग्रहार्थमादिदेश। प्रतीहारानुपकरण संभार संग्रहार्थमादिदेश। एवं गुरूच्चारणम् अनुच्चारणम् अर्धघण्टां कारयतु, वारं वारं कारयतु, एकमेव वाक्यं त्रिवारं चतुर्वारं कारयतु। गुरु उच्चारणम् अनुच्चारणम् अनु उच्चारणम् अनुच्चारणम् उच्चारणं प्रोनौन्सियेशन्। गुरु अनु इत्युक्ते किं? गुरु अनु इत्युक्ते एकं वदति सः। गुरुः वदति, शिक्षकः अनुवदति। शिक्षकः अथवा प्रथम उच्चारणम् अनुच्चारणं स्वयं करणीयं चेत् गुरु न, स्वयं न करणीयं न भवति। अत एव इदानीं स्वयं पठतु इति वदति चेत् इदानीमपि भवन्तः किञ्चित् पठनं कारयन्ति कक्षायां, परन्तु छात्रः कथं पठति? एवं समतिक्रामत्सु, एवं छात्राः पठन्ति, मन्दं मन्दम् अक्षरम् अक्षरं योजयित्वा पठन्ति। तदा समयः अधिकः भवति, सर्वेषां जामिता भवति। सत्यमस्ति किल? इदानीं सा समस्या। किमर्थं से मन्दं मन्दं? ते इदानीम् अक्षरम् अक्षरं केवलं जानन्ति। ए व म स म, तेषाम् इदानीं यूनिट् इति वदति किल, घटकम्। अक्षरं केवलं घटकत्वेन ते ध्वनिम् अपि च ए इति एकारम् एवम् इति एकध्वनि यूनिट् रूपेण ते न श्रुतवन्तः, न दृष्टवन्तः। इदानीम् एवम् इति यदा शिक्षकः वदति, सः अक्षराणि न स्वीकरोति, पूर्णशब्दं स्वीकरोति, पूर्णं शब्दम् अत्र पश्यति। यथा सकार अवगमनेन सकार उच्चारणं कर्तुं शक्नोति, एवम् इति शब्द दर्शनमात्रेण सः एवम् इति शब्द उत्पादनं कर्तुं शक्नोति। इदानीं सः पठनसमये ब्रह्म इति तक्षणं ब्रह्म इति
मन्दं मन्दं पठति। किमर्थं तस्य ब्रह्म इति श्रवणं ब्रह्म इति शब्ददर्शनं तेन न कृतं, तत् वारं वारं करणीयं। ब्रह्मा वा ब्रह्मा? ब्रह्म हकारः लुप्तः इव भवति, तत् गौणत्वं प्राप्नोति, तदर्थं परम्परया तथा तत् अनुमतं। ब्रह्म इति अन्याचुरल् भवति, उच्चरितुं न शक्नोति, अतः तद्विषये आग्रहं न करोतु। एवं शब्दाः आरम्भे इदानीम् अक्षरस्तरतः शब्दस्तरं सः गच्छेत्, पश्चात् शब्दसमूहम् एवं समतिक्रामत्सु दर्शन समतिक्रामत्सु इति पूर्णशब्दं श्रुत्वा श्रुत्वा तस्य कर्णसंस्कारः भवेत्। समतिक्रामत्सु शब्ददर्शनमात्रेण सः उच्चारणं कर्तुं शक्नोति, दर्शनमात्रेण सः तत्र सन्धिविभागं कर्तुं शक्नोति, तदर्थम् एतादृश पठनाभ्यासः करणीयः सर्वैरपि। वाक्यशः एवं करणीयमस्ति वा? एकपृष्ठं यावत् यदि शिक्षकः पठति अनन्तरं न न न न न न न एतत् प्रतिवाक्यम् अथवा दीर्घवाक्यं चेत् लघु लघु वाक्यं, वाक्यस्य लघु लघु भागः, द्वित्रशब्दाः। एतत् किमर्थं? सः शब्दं शृणोति, तत् शब्दध्वनिं शृणोति। इदानीम् अक्षरस्य ध्वनिः अस्ति किल, तत् लघुतः बृहत् तस्य श्रवणसंस्कारः भवेत्। सः तदा शब्दान् पूर्णतया उत्पादयितुं शक्नोति। पुनः वाक्यार्थं सः उत्पादयितुं शक्नोति, वाक्यार्थं सः मनसि स्थापयति। यथा वाक्यार्थम् इति, वाक्यम् अर्धं शब्दद्वयमस्ति, पूर्णतया वाक्यार्थम् इति सः स्मरणे स्थापयति, अत्र ध्वनिमुद्रणं भवति। तथा ध्वनिमुद्रितं चेदेव सः पुनः मुखात् आनेतुं शक्नोति, अन्यथा न। सो तथा लैंग्वेज एक्सपोजर इति कथ्यते किल, श्रवणसंस्कारः इति वयं वदामः, भाषासंस्कारः श्रवणसंस्कारः, सः संस्कारः कारणीयः कर्णयोः छात्रान् बालयान् कारयामः। अत्रापि भाषायां ते सर्वे बालाः। सो L2 L3 इत्यादि कक्ष तेन किं भवति, पुनः किम् आरम्भे उच्चारणम् अनुच्चारणम् एतद् सामान्यपठनम् अभवत्, पुनश्च तेन सह तस्य सामान्य अर्थविवरणं कारयतु। बहु इदानीं जगतः इति, जगत् इति तकारान्तशब्दः नपुंसकलिङ्गम् एवं सर्वं बहु तस्य व्याकरणविवरणं न, कान्सेप्ट् यथा रामस्य इति अस्ति, जगत् जगतः, अग्रे गच्छतु, सः केवलं भावं जानातु। बहुशः भवताम् अध्ययनकाले, मम काले अपि आसीत्, भवतां रेवत्यादीनां काले न स्यात्, नान् डिटेल्ड् टेक्स्ट् इति भवति स्म विद्यालये। अद्यत्वे तादृशं न भवति, तत्र तस्य विस्तृतव्याख्यानं न भवति, पठित्वा सामान्यरूपेण प्रश्नोत्तरं लिखति, तद्वत् नान् डिटेल्ड् टेक्स्ट् इव पुस्तकानां पठनं करणीयं, वाचनं करणीयं। पठनेन छात्राणां वोकाबुलरी अधिकं भवति, एवं पुस्तकपठनेन, अन्यथा शब्दभण्डारं न वर्धते, अवगतं? सो L2 L3 L4 इत्यादिषु तेषां ध्वनिसंस्कारं कारयितुं पाठनाभ्यासः कारणीयः। तेन वयं तत्र कंटेंट अपि दातुं शक्नुमः, किञ्चित् सामग्री निर्माणं करणीयं। योगविषये एकः पाठः भवतु, स्वस्थजीवनम् आयुर्वेदविषये एकः पाठः भवतु, वेदान्तविषये एकः पाठः भवतु, एवं कतिचन पाठान् वयं सज्जीकृत्य अनूद्य सज्जीकुर्मः, तस्य वाचनं कारयामः, ते कंटेंट अपि प्राप्तवन्तः। इदानीं सन्देशतः लेखान् स्वीकर्तुं शक्नुमः। पुनः समापयामि, तत्र समयः अस्ति इति समापयामि। पाठने अपि सुभाषितम् इदानीम् अस्ति, इदानीं पश्यतु, सुभाषितं पाठयति। इदानीं वयं कथं पाठयामः? सुभाषितं पाठयति चेत्, श्लोकं पाठयति चेत् प्रथमं श्लोकं दर्शयति प्रोजेक्टर् द्वारा अथवा टेक्स्ट् द्वारा, अनन्तरं तस्य पदविभागं कारयति, अन्वयं कारयति, अनन्तरं विवरणं ददाति। एवं करोति किल? न, एवं न, विपरीतं करोतु, न चाण्टिङ्ग् अपि न करोतु। प्रथमं सुभाषितस्य अर्थः यः अस्ति, भावः, विचारः,
भवतां वाक्येषु वर्णनं करोतु। सः विचारं ज्ञातवान्, विषयं ज्ञातवान्। तत्पश्चात् सुभाषितस्य अन्वयवाक्यं यद् भवति, आरम्भे भवान् भवदीयपदैः भवदीयशब्दैः तं विषयं दत्तवान् प्रथमसोपाने। द्वितीयसोपाने श्लोकस्य यानि पदानि सन्ति, श्लोकस्य अन्वयं करोति चेत् तत्रत्य पदानि लभ्यन्ते, तैः पदैः वदतु, तस्य परिचयं कारयतु। सुभाषितस्य अर्थमपि ज्ञातवान्, तत्रत्य सुभाषितस्य पदानि अपि ज्ञातवान्। तदनन्तरं सुभाषितं ददातु। सः एव पदविभागं करोति, सः एव अन्वयं करोति, सरलं भवति। अनन्तरं विशेषव्याख्यानं करोति, व्याकरणव्याख्यानं। बस् एवं श्लोकाः पाठनीयाः। इदानीं पद्धतिपरिवर्तनं करोतु। भवतु, समयः अभवत्, गच्छामः। इतोपि समयः अस्ति। अत्र जनाः प्रथमम् अन्यजनाः गच्छन्ति, वयं तु पञ्चनिमिषं पद्धतिः तथा नास्ति, समये एव। मुख्यतया एतावदेव कथनस्य मम आशयः। अहम् अंशद्वयं स्पृष्टवान् अद्य। एकं तु अस्माकं भाषास्तरः इदानीम् अग्रिमस्तरः अस्माभिः प्राप्तव्यः। तदर्थं पठनमपि करणीयं, लेखनमपि करणीयं, परिष्कारः करणीयः, चिन्तनं करणीयं, रेफरेन्स् करणीयं, पुस्तकेषु अन्वेषणं करणीयम्। एतानि सर्वाणि करणीयकार्याणि इति प्रथमम् अहम् उक्तवान्। द्वितीयं, वयं याः L1 यथा अस्ति तथैव भवतु, L2, L3, L4 इत्यादि कक्षासु अन्य या प्रगतशिक्षणकक्षाः सन्ति, तत्र अस्माभिः इदानीं यत् पाठनं क्रियते सम्भाषण आधारेण एव तत्र पाठनमस्ति, वाक्यस्तरे एव पाठनमस्ति, नियमविवरणं करोति, वाक्य उदाहरणसमन्वयं करोति, तन्न तेन तत् करणीयं। केवलं तत् न, तेन सह पठनाभ्यासः कारणीयः। तत्र लेखनाभ्यासः, छात्राणां लेखनाभ्यासम् इदानीं पठनाभ्यासं कारयतु। L4, L5 मध्ये लेखनाभ्यासं कारयतु। L2, L3 मध्ये लेखनाभ्यासः अधिकं। यावत् सः पठितुं न शक्नोति तावत् लेखितुं न शक्नोति, लिप्या अपि सः लेखितुं न शक्नोति। इदानीं सः वेगेन पठितुं किमर्थं न शक्नोति इत्युक्ते तस्य ध्वनिसंस्कारः न जातः। यावत्पर्यन्तं ध्वनिसंस्कारः, लिपिदर्शनं, यथा सम्भाषणम् इत्युक्ते श्रुतस्य मुखेन उच्चारणं, पठनम् इत्युक्ते श्रुतस्य दृष्टस्य च सम्बन्धकल्पनं, तस्य मुद्रणं, लिप्याः ध्वनेः च द्वयोः तत्र सिङ्क्रोनैसेशन्, संयोगः भवेत् मस्तिष्के। तदा लिपिदर्शनमात्रेण ध्वनि उत्पादनं भवति मुखात्। तत् इदानीं तं संस्कारं वयं न कारितवन्तः, मस्तिष्कस्य, छात्रस्य मस्तिष्कस्य तं संस्कारं न कारितवन्तः, अतः सः पठितुं न शक्नोति। अवगतं किल? अतः तस्य वेगः नास्ति। तत् कारयतु, छात्रः वेगेन पठितुं शक्नोति। एकवारं सः यदा वेगेन पठितुं शक्नोति, तदर्थं 2-3 मासानाम् अभ्यासः आवश्यकः। सः तदा श्लोकान् सर्वान् स्वतन्त्रतया पठितुं शक्नोति। नो चेत् इदानीमपि भवन्तः पश्यन्तु, भगवद्गीताश्लोकपठने भवतामपि कष्टं भवति, एक्वैण्टेन्स् न जातं भवतां, लिप्याः ध्वनेः च। छात्राणां तत् कारणीयम्। एक न्यूनता, सा न्यूनता अस्माभिः पूरणीया अस्माकं पठने। एवं पठनलेखनयोः विषये इतः परम् अधिकं चिन्तनीयम्। सुभाषितानां कथं पाठनं करणीयम् इत्यपि इदानीम् उक्तवान्। श्लोकानां सर्वेषाम् अनया रीत्या पाठनं करणीयं। तादृशाः अन्ये अपि उपायाः सन्ति चेत् वदतु। तथा बहवः सन्ति। नाम एवमेव तत् नियमानां पाठनम्। इदानीं पाठनं कथं क्रियते? प्रथमं वयं नियमविवरणं कुर्मः, सूत्रविवरणं करोति अथवा नियमविवरणं करोति, अनन्तरम् उदाहरणं दर्शयति। एतत् एव रूल् टु एक्साम्पल् अप्रोच् अस्ति। एक्चुअली एक्साम्पल् टु रूल् अप्रोच् भवेत्। उदाहरणानि प्रथमं 5 उदाहरणानि वदतु, ततः किं भवान् जानाति छात्रं पृच्छतु, सः एव मनसि
नियमनिर्माणं करोतु, तस्य मुखात् वाचयतु, अनन्तरं तत् व्यवस्थितरूपेण परिष्कारं करोतु। सो नियमानां पाठने अपि विपरीतक्रमः करणीयः। सो एवं 10 उदाहरणानि ददातु, इतः भवान् किम् अवगच्छति इति पृच्छतु। तदा इदानीं ल्यप् प्रत्ययपाठः करणीयः। उपसर्गादिकं पाठितम् इति चिन्तयतु। इदानीं गत्वा पठित्वा इत्यादि 10 अत्र सन्ति। आगत्य अत्र प्रक्षाल्य एवं सर्वम् अस्ति उपसर्गसहितं, तस्य विश्लेषणं कारयतु। अत्र गत्वा आगत्य आरम्भे कः कः भेदः इति प्रथमम् अत्र प्रथम एतन्मध्ये एतद् द्वितीये विसर्गः अस्ति इत्यादि सः उपसर्गः अस्ति इति सः वदति। अग्रे किम् अस्ति, कः भेदः, अत्र अत्र तत्र कः भेदः, अर्थभेदः अस्ति वा न वा, एवं पृष्ट्वा भवान् एकेन वाक्येन आरम्भे वक्तुं शक्नोति। त्वा प्रत्ययस्य यत्र यत्र त्वा प्रत्ययः अस्ति तत्र उपसर्गपूर्वकधातूनां ल्यप् भवति, एकवाक्येन वक्तुं शक्नोति। तस्य एतत् कारयित्वा, चिन्तनं कारयित्वा तस्य मुखात् नियमम् आनयतु, आजीवनं सः स्मरति। व्याकरणपाठस्य भवन्तः अपि च मम अपरमपि निवेदनमस्ति, भवद्भिः एतत् सर्वं प्रयोगः करणीयः। इदानीं भवन्तः L2, L3, L4 इत्यादि कक्षाः चालयन्ति। गतवारं चालितम् अथवा L1 अपि भवतु, गतवारं चालितम्, एतद्वारं चालयति, गतवर्षे कक्षा कृता, एतद्वारं नूतनप्रयोगाः सन्ति वा? प्रत्येकवारं नूतनप्रयोगाः करणीयाः, नूतन उदाहरणवाक्यानि प्रयुक्तव्यानि, केचन अंशाः। गच्छामः। धन्यवादः।